श्रीगुरुभ्यो नमः। वागीशाद्या सुमनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्याः स्युः तं नमामि गजाननं। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। प्रथमाध्यायस्य चतुर्थे पादे द्वितीयम् अधिकरणम् उद्भिदधिकरणम्। अत्र किं विचार्यते? उद्भिदादिशब्दानां गुणसमर्पकत्वम् उत नामधेयत्वम् इति विचारः अस्मिन् अधिकरणे क्रियते। पूर्वस्मिन् अधिकरणे नामधेयानां प्रामाण्यं निरूप्य अधुना तदुपजीव्य अत्र अग्रे उद्भिदादिशब्देषु विचारः क्रियते इति कृत्वा पूर्वाधिकरणेन अस्य अधिकरणस्य उपजीव्य उपजीवक भावसंगतिः वर्तते। अस्मिन् अधिकरणे श्लोकद्वयम् उल्लिखितम्। गुणोऽयं नामधेयं वा खनित्रयस्य निरुक्तितः ज्योतिष्टोमं समाश्रित्य पश्वर्थं गुणचोदनात् फलोद्भेदात् समानैषा निरुक्तिर्यागनाम्न्यपि नामत्वमुचितं यागसामानाधिकरण्यतः। श्लोकस्य अर्थः अग्रे अन्ते उच्यते। उद्भिदा यजेत पशुकामः इत्यत्र तृतीयान्तेन उद्भित् पदेन यः अर्थः विवक्षितः सोऽयं यागे कश्चित् गुणः स्यात्। पूर्वपक्षी कथयति उद्भिदा यजेत पशुकामः इत्यस्मिन् वाक्ये विद्यमानेन उद्भिदा इति तृतीयान्तपदेन यः अर्थः बोध्यते सः अर्थः कीदृशः स्यात् इत्युक्ते अवश्यं यागोद्देशेन विधीयमानः कश्चन गुणः स्यात् इति कथयति। पश्यन्तु, उद्भिदा यजेत पशुकामः इत्यत्र तृतीयान्तेन उद्भित् पदेन यः अर्थः विवक्षितः सः अयम् अर्थः यागे कश्चित् गुणः स्यात्, यागोद्देशेन विधीयमानः गुणः स्यात्। किमिव? दृष्टान्तं प्रदर्शयति। दध्ना जुहोति इत्यनेन गुणविधिना समानत्वात्। अयं विधिः उद्भिदा यजेत पशुकामः इति विधिः दध्ना जुहोति इति विधिना सह तुल्यः वर्तते। कथम्? अग्निहोत्रं जुहोति इति उत्पत्तिवाक्यं, तेन वाक्येन यत् कर्म उत्पन्नं तदुद्देशेन दध्ना जुहोति इति वाक्येन गुणः विधीयते, द्रव्यं विधीयते। तत्रापि दध्ना इति तृतीयान्तं पदम् अस्ति। अत्रापि तथैव उद्भिदा इत्यत्रापि तृतीयान्तं पदं वर्तते। तेन तत्तुल्यता अवगम्यते। दध्ना जुहोति इत्यनेन गुणविधिना समानत्वात्, उद्भिदा यजेत इति वाक्यस्य समानत्वात्। तदानीं कश्चन प्रश्नः स्यात्, दध्ना जुहोति इत्यत्र दधि शब्दस्य द्रव्यम् अर्थः इति लोके प्रसिद्धम्। दधि शब्दस्य अर्थः कः इति पृष्टे बालोऽपि वदति पयो विकारः द्रव्यम् इति वदति। परन्तु उद्भित् शब्दस्य अर्थः लोके न प्रसिद्धः। तर्हि कथं दध्ना जुहोति इति वाक्येन सह अस्य तौल्यत्वं वक्तुं शक्यते? तुलना कर्तुं न शक्यते। उभयोः समानता नास्ति। कुतः? दधि शब्दस्य द्रव्यम् अर्थः इति लोके प्रसिद्धम्,
उद्भिद शब्दस्य तु अर्थः लोके न प्रसिद्धः इति कृत्वा इति प्रश्नः स्यात् तस्य प्रश्नस्य उत्तरं पूर्वपक्षिणा दीयते अधुना। अथ उच्यते यदि एवं उच्येत एवं यदि वदेत् सिद्धान्ति किमिति दधिशब्दार्थः लोके प्रसिद्धः उद्भिद शब्दार्थस्तु अप्रसिद्धः लोके इति कदाचित् वदेत् इति चेत् न तन्न तथा न वक्तव्यम्। कुतः रूढ्यभावे अपि अवयवार्थ निरुक्त्या तत्प्रसिद्धेः उद्भिद शब्दस्य कश्चन अर्थः लोके प्रसिद्धः वर्तते एव। तत्र रूढ्यर्थः यौगिकार्थः इति अर्थे द्वैविध्यं प्रदर्श्यते। कथम् अवयवार्थ योजनां विना अवयवार्थ प्रतीतिं विनापि यस्य शब्दस्य अर्थः साक्षात् बुध्यते सः रूढ्यर्थः प्रसिद्धार्थः इत्युच्यते। पश्यन्तु घटः इति पदश्रवणोत्तरं झटिति घटरूपस्य अर्थस्य बोधः भवति, न तु घकारस्य अयमर्थः टकारस्य अयमर्थः इति अवयवार्थस्य अवगत्यनन्तरं घटशब्दस्य अयमर्थः इति बोधः न जायते। अभिप्रायः गृहीतः वा? रूढ्यर्थः कीदृशः भवति इति सम्यक्, परन्तु क्वचित् तथा न भवति। पंकजादि शब्दं स्वीकुर्मः चेत् तत्र पश्यन्तु पंकात् जायते इति पंकजं, जलजम् इति वर्तते। जलजम् इति तु कमलस्य वाचकः शब्दः, जलात् जायते इति जलजम् इति उच्यते किल। तत्रापि योगरूढिः इति उच्यते, सः अन्यः विषयः। अधुना यौगिकार्थ बोधनार्थं मया इदम् उदाहरणं गृहीतम्। अस्मिन् उदाहरणे पश्यन्तु, जलज इति अवयवद्वयं वर्तते। जलशब्दः एवं ज इति कश्चन शब्दः वर्तते। उभयोः अर्थः कः इति आदौ अवगन्तव्यम्। जलात् इति जलशब्दस्य अर्थः, ज शब्दस्य जायते इत्यर्थः इत्येवं अवयव अर्थ अवगति पूर्वकमेव शब्दार्थावग अवगतिर्भवति। तर्हि एतादृशस्थले रूढ्यर्थः इति व्यवहारः न भवति, किन्तु यौगिकार्थः इति व्यवहारः भवति। उभयोः भेदः गृहीतः किल, अर्थः गृहीतः वा? पश्यन्तु, दधि इति शब्दश्रवण अनन्तरमेव झटिति किञ्चित् द्रव्यं बुध्यते एव। तर्हि द्रव्यं यद् बुद्धं तत् रूढ्यर्थः वा यौगिकार्थः वा? रूढ्यर्थः, समीचीनं। तर्हि दधिशब्दोत्तरं यः अर्थः बुध्यते सः रूढ्यर्थः लोके अत्यन्तं प्रसिद्धार्थः वर्तते। तद्वत् उद्भिद शब्दस्य अर्थ प्रसिद्धिः नास्ति यद्यपि, अथापि यौगिकार्थः कश्चन प्रसिद्धः भवत्येव इति कः कथयति? पूर्वपक्षी कथयति। समीचीनं, तदेव वदति। पश्यन्तु, तन्न इति किं वारयति पूर्वपक्षी? उद्भिद शब्दस्य यः अर्थः सः लोके न प्रसिद्धः इति यदुक्तं सिद्धान्तिना तत् न। यद्यपि रूढ्या प्रसिद्धिर्नास्ति, रूढ्यर्थः कश्चन प्रसिद्धः नास्ति, अथापि यौगिकार्थः प्रसिद्धः एव। रूढ्यभावे अपि अवयवार्थ निरुक्त्या तत्प्रसिद्धेः इत्युक्ते उद्भिद शब्दार्थस्य प्रसिद्धेः इति पूर्वपक्षी अकथयत्। तर्हि अग्रे कः प्रश्नः भवेत्? भवता उच्यते यौगिकार्थः कश्चन वर्तते इति, कः सः इति चेत् वदति, उद्भिद्यते भूमिः
अनेन इति व्युत्पत्त्या खनित्रवाची असौ शब्दः खनित्रवाची खनित्र बोधकः अयं शब्दः उद्भित् शब्दः खनित्रम् इत्युक्ते ज्ञायते किल तमिळ् भाषायां किम् उच्यते तस्य गडपारे मण्वेट्टि गडपारे तथा उच्यते तदेव भूमेः खननार्थं यत् उपयुज्यते सः पदार्थः तदेव वदति उद्भिद्यते भूमिः अनेन द्रव्येण इति व्युत्पत्त्या खनित्रादिवाची इति उक्तं चेत् सम्यक् भवति खनित्रादिवाची असौ शब्दः अयं शब्दः खनित्रादिवाचकः भवति तर्हि कश्चन अर्थः प्रसिद्धः लोके वर्तते इत्येव आगतम् न च अत्र पशुफलकः कश्चित् यागः विधीयते इति वाच्यं पश्यन्तु सिद्धान्ती अग्रे किं वक्ष्यति इत्युक्ते उद्भित् शब्दः यागनामधेयम् इति वदिष्यति तर्हि उद्भित् शब्दस्य व्युत्पत्तिः यागविषयेपि सम्भवति कथम् उद्भिद्यते पशुरूपं फलम् अनेन इति उद्भित् यागस्य नामधेयमिदम् अस्मिन् वाक्ये उद्भिदा चेत् पशुकामः इत्यस्मिन् वाक्ये पशुरूपफलनिर्देशः वर्तते तथा च तादृश पशुरूपं फलम् उत्पादयति अयं यागः इति कृत्वा अस्य यागस्य उद्भित् इति संज्ञा एवमपि वक्तुं शक्यते किल किमर्थं द्रव्यवाचकत्वमेव इति पूर्वपक्षिणा उच्यते इति कः पृच्छेत् सिद्धान्त तदेव मनसि निधाय पूर्वपक्षी वदति न च अत्र पशुफलकः कश्चित् यागः विधीयते इति वाच्यं पशूनां गुणफलत्वात् इत्युक्ते अत्र उद्भिद् इति यागस्य नामधेयं नास्ति द्रव्यमेव तादृशद्रव्यं किमुद्देशेन विधीयते इत्युक्ते पशुरूपफलोद्देशेन विधीयते अस्माभिः एतादृशं वाक्यं पूर्वमेव दृष्टं वर्तते दध्ना इन्द्रियकामस्य जुहुयात् इति अस्माभिः एकं वाक्यं पठितं षड्विधिप्रकारनिरूपणवेलायां चतुर्थविधिप्रकारः अयमुक्तः स्मर्यते किल अग्निहोत्रं जुहोति अग्निहोत्रं जुहुयात् स्वर्गकामः दध्ना जुहोति अनन्तरं दध्ना इन्द्रियकामस्य जुहुयात् इति पठितं न्यायप्रकाशे धात्वर्थस्य आश्रयत्वेनापि अन्वयः इति निरूपयितुम् अयं प्रकारः आरब्धः आसीत् तत्र अस्माभिः अधुना अवगन्तव्यः विषयः अंशः कः अस्ति इत्युक्ते दध्ना इन्द्रियकामस्य जुहुयात् इत्यत्र दधि विधीयते किमुद्देशेन विधीयते अग्निहोत्र कर्मोद्देशेन वा अथवा अन्योद्देशेन वा अग्निहोत्र कर्मोद्देशेन इन्द्रियरूपफलोद्देशेन दध्ना जुहोति इत्यत्रैव अग्निहोत्र उद्देशेन दधि विधीयते दध्ना इन्द्रियकामस्य जुहुयात् इत्यत्र इन्द्रियरूपफलोद्देशेन दधि विधीयते गुणाय फलाय गुणविधिः इति तत्र ग्रन्थे अस्माभिः पठितं फलाय गुणविधिः तद्वदेव अत्रापि पशुरूपफलोद्देशेन उद्भित् नामक द्रव्यं विधीयते इति कः वदति पूर्वपक्षी वदति किमर्थम् एवं वदति सिद्धान्तिना भवता किमुक्तं पशुरूप फलम् उत्पाद्यते अनेन इति व्युत्पत्त्या उद्भित्पदं कर्मनामधेयम् इत्युक्तं तथा नास्ति अत्र कर्म न विधीयते कर्म आश्रयं भवति तर्हि किं विधीयते दध्ना इन्द्रियकामस्य जुहुयात् इत्यत्र पशु इन्द्रियरूपफलोद्देशेन दधि यथा विहितं तद्वदेव अत्रापि पशुरूपफलोद्देशेन उद्भिद्द्रव्यं विधीयते
तस्मात् उद्भिद् इति कर्मणः नामधेयं भवितुं नार्हति इति पूर्वपक्षी कथयति। अत्र पूर्वपक्षनिरूपणावसरे उदाहरणान्तरं किञ्चित् प्रदर्शितम्। अस्माभिः पठितमस्ति इति कृत्वा दध्ना इन्द्रियकामस्य जुहुयात् इति उदाहरणं गृहीतम्। अत्र किम् उदाहरणं पश्यन्तु। पशूनां गुणफलत्वात् इति एतावत्पर्यन्तं पठितं। यथा इत्यारभ्य उदाहरणं प्रदर्श्यते। गोदोहनेन पशुकामस्य प्रणयेत् इत्यत्र पशवः गोदोहनगुणस्य फलं तथा इह खनित्रगुणस्य फलमस्तु। किं स्थलमिदम् इत्युक्ते अपां प्रणयनमस्ति किल। अपां प्रणयनार्थं किञ्चित् पात्रम् अवश्यं भवति। पात्रं विना प्रणयनं कर्तुं न शक्यते। तर्हि तत्र आधारभूतं यत् पात्रं तत् सामान्यप्रयोगे यत्किञ्चित् भवितुमर्हति। यदि यजमानः पशुकामनावान् स्यात्, पशुकामः स्यात्, तर्हि गोदोहनेन अपां प्रणयनं कुर्यात् इति वर्तते। गुणाय फलाय गुणविधिः अत्रापि। अत्र फलं किं? पशुः। तदुद्देशेन किं विधीयते? अपां प्रणयनद्वारा साधनत्वेन फलोद्देशेन साधनं किमत्र? गोदोहनपात्रं। प्रतिदिनं यस्मिन् पात्रे दोहनं क्रियते तत् पात्रमेव अत्र विधीयते साधनत्वेन। मध्ये द्वारं किमस्ति इत्युक्ते अपां प्रणयनम्। अवगतं वा? किमुद्देशेन विधीयते इत्युक्ते फलोद्देशेन। कीदृशफलोद्देशेन? पशुरूपफलोद्देशेन विधीयते। अत एव फलाय गुणविधिः, फलाय पशुरूपफलाय गुणविधिः, पात्रविधिः, गोदोहन पात्रविधिः अत्र वर्तते। तथा च तद्वदेव अत्रापि पशुरूपफलोद्देशेन उद्भिद्द्रव्यं विधीयते इति पूर्वपक्षी कथयति। यथा गोदोहनेन पशुकामस्य प्रणयेत् इति शिष्टं पदं वर्तते। इत्यत्र पशवः गोदोहनगुणस्य फलं भवति तथा इह खनित्रगुणस्य फलमस्तु। यदि चमसेन अपः प्रणयेत् इति विहितं प्रकृतम् अपां प्रणयनम् आश्रित्य गोदोहनं विधीयते तर्हि अत्रापि ज्योतिष्टोमेन यजेत इति विहितं प्रकृतं ज्योतिष्टोममाश्रित्य खनित्रं विधीयताम्। मध्ये कश्चन प्रश्नः भवेत्। भवता उच्यते अत्र फलाय गुणविधिः इति। यत्र फलाय गुणविधिः उच्यते, निरूप्यते, तत्र कर्म किञ्चित् आश्रितं भवति। आश्रयरूपं कर्म किञ्चित् भवति। पश्यन्तु, दध्ना इन्द्रियकामस्य जुहुयादिति एकम् उदाहरणम् अस्माभिः दृष्टं। तत्र आश्रयीभूतं कर्म किम् अस्ति? अग्निहोत्रम्। तद्वत् अत्र यद् उदाहरणं प्रदर्शितं गोदोहनेन पशुकामस्य प्रणयेदिति, अस्मिन् स्थले आश्रयीभूतं कर्म किम् अस्ति? प्रणयनकर्म। प्रणयन अपां प्रणयनं कर्म वर्तते। तद्वत् उद्भिदाय चेत् पशुकामः इत्यत्र किमपि कर्म नास्ति चेत् नास्ति इत्येव वक्तव्यं। कुतः? इदं वाक्यं कस्मिंश्चित् प्रकरणे न पठितमस्ति इति कृत्वा किञ्चित् कर्म आश्रयीभूतं न लभ्यते। यदि अत्रैव किञ्चित् कर्म विधीयते इति उच्यते तर्हि तस्यैव नामधेयं भवति उद्भित् शब्दः। अवगतं वा कः क्लेशः अस्ति इति? तर्हि आश्रयीभूतं कर्म किम् इत्येव नावगम्यते इति प्रश्नः भवेत्। तदानीं पूर्वपक्षी कथयति तथा नास्ति। ज्योतिष्टोमेन स्वर्गकामो यजेत इति वाक्येन यत् कर्म विहितं तदेव कर्म अत्र आश्रयः भवति इति कथयति। अर्थः गृहीतः वा? गृहीतः। तदेव वदति। पश्यन्तु, यदि
चमसेन अपः प्रणयेत् इति वाक्यविहितम् अपां प्रणयनं प्रकृतम् अपां प्रणयनम् आश्रित्यैव किं विधीयते? गोदोहनपात्रं विधीयते। तर्हि तत्र अपां प्रणयनम् आश्रयः इति ज्ञायते। तद्वत् अत्र प्रकृते नास्ति इति चेत् न अस्ति इत्युच्यते। प्रकृतम् अपां प्रणयनम् आश्रित्य गोदोहनं विधीयते। तर्हि अत्रापि उद्भिदाय चेत पशुकामः इत्यत्रापि ज्योतिष्टोमेन यजेत इति वाक्येन विहितं प्रकृतं ज्योतिष्टोमम् आश्रित्य खनित्रं विधीयताम्। तर्हि वाक्यार्थः कः भवति? ज्योतिष्टोमाश्रितेन उद्भिद्द्रव्येण पशुरूपं फलं भावयेत् इति वाक्यार्थः भवति। अग्निहोत्र आश्रितेन दध्ना इंद्रियरूपं फलं भावयेत् इति यथा वाक्यार्थः वर्णितः तद्वदेव अत्रापि इति कथयति। तस्मात् उद्भिद शब्देन गुणः एव विधीयते इति कृत्वा गुणविधिरेव तस्मात् गुणविधिः इति प्राप्ते ब्रूमः सिद्धान्तः। ஒரு சம்சயம். இந்த மேல இருக்க நச்சாத்திர பசுபலகா கஷ்டித் யாகோ விதீயதே அப்படின்னு இதி வாட்சியம் அப்படின்னு ஒரு சொன்னார். அது மட்டும் கொஞ்சம் புரியுது. पश्यन्तु, सिद्धान्ती किं पृच्छति? अत्र पशुफलकः यागः विधीयते, उद्भिन्नामक यागः विधीयते इत्यस्तु। किमर्थं? पश्यन्तु, उद्भिद इति पदस्य अर्थः कः इति स्पष्टं न ज्ञायते। योगवृत्त्या अस्माभिः अर्थः वक्तव्यः। सा योगवृत्तिस्तु उभयत्र समाना इत्यस्य अयम् अभिप्रायः। उद्भिद्यते पशुरूपं फलम् अनेन इति यागवाची अपि भवति अयम् उद्भिद शब्दः। एवमेव उद्भिद्यते भूमिः अनेन इति खनित्रादिवाची अपि भवति। उभयत्र व्युत्पत्तिः समाना अस्ति। तर्हि उद्भित् इति यागस्य नामधेयमस्तु। तदानीं किं भवति? उद्भित् इति प्रकृतकर्मणः नामधेयम्। कथं व्युत्पत्तिः? अयम् उद्भिद्यागः अनुष्ठितः चेत् सः किं भवति? फलं जनयति, उत्पादयति, उद्भिद्यते, उत्पाद्यते। किम् उत्पाद्यते? पशुरूपं फलम् अनेन यागेन इति कृत्वा अयं यागः उद्भिन्नामकः इत्यपि वक्तुं शक्यते किल? एतत् सिद्धान्तिना उच्यते। न च इत्यत्र आरभ्यते किल? सिद्धान्ती एवं कथयेत् परन्तु न वक्तव्यं तथा इति पूर्वपक्षी कथयेत्। स्पष्टः अर्थः गृहीतः किल अधुना? அந்த உத்பித்யதே பசுரூப பலம் அப்படிங்கிற வாக்கியார்த்தம் தான் சரியா புரியாம இருந்தது. உத்பித்யதே நாம உற்பத்தியதே அப்படின்னு வச்சு. கணித்திர விஷயத்துல உத்பித்யதே நாம பூமியை பேதனம் பண்றதுன்னு அர்த்தம். एवं विद्यते इत्यर्थः। अधुना सिद्धान्तः उच्यते पशुकामो यजेत इत्यस्य पदद्वयस्य अयमर्थः पशुरूपं फलं यागेन कुर्यात् इत्यर्थः। अधुना उद्भिद शब्दस्य अर्थः कः इति अग्रे चिन्तयामः। यजेत पशुकामः इत्यस्ति किल? तयोः पदयोः कः अर्थः इति चेत् एतादृश अर्थः लभ्यते। पशुरूपं फलं यागेन कुर्यात् इति। तत्र केन यागेन इत्यपेक्षायाम् उद्भिदा इति तृतीयान्तं पदं यागनामत्वेन अन्वयति। पश्यन्तु, एकस्य शब्दस्य अर्थनिर्णये क्लेशः अस्ति। क्लेशः इत्युक्ते संशयः अस्ति। अयं शब्दः द्रव्यवाचकः वा अथवा कर्म संज्ञाबोधक कर्म नामधेयबोधकः वा नामबोधकः वा शब्दः इति संशयः वर्तते। एवं संशये सति
यस्य विषये अपेक्षा वर्तते, यद्विषयक अपेक्षा वर्तते, तस्य बोधकत्वेनैव पदस्य ग्रहणं कर्तव्यम्। अभिप्रायः कः? पशुना यजेत पशुकामः इति पदद्वयं श्रुत्वा अनेन यागेन पशुरूपं फलं भावयेत् इति अर्थः गृहीतः। तदनन्तरं कः प्रश्नः उत्थितः भवति? अनेन यागेन इत्युक्ते केन यागेन इति प्रश्नः भवति। तर्हि तादृश संशय निवर्तकः एव भवति अयं शब्दः। यद्विषयक आकांक्षा भवति तदाकांक्षापूरकत्वमेव शब्दस्य वक्तव्यमस्ति। अभिप्रायः गृहीतः वा? गृहीतः। तदेव वदति, पश्यन्तु, पशुरूपं फलं यागेन कुर्यादिति। तत्र केन यागेन इत्यपेक्षायाम् उद्भिदा इति तृतीयान्तं पदं यागनामत्वेन अन्वेति। कथम्? उद्भिद्यते पशुफलम् अनेन यागेन इति निरुक्त्या नामत्वम् उद्भित्पदस्य उपपद्यते, समञ्जसं भवति। एवमपि गुणविधि नामधेयत्वयोः निर्वचन साम्यात् न निर्णयः इति चेत् मैवम्। तदानीं पूर्वपक्षी एवं पृच्छेत्, उभयोः इदं समानं भोः। पश्यन्तु, पशुना यजेत, क्षम्यताम्, अनेन यागेन पशुरूपं फलं भावयेत् इति अर्थः उक्तः। ततः परम् एवमपि प्रश्नः भवति, केन द्रव्येण इत्यपि प्रश्नः भवति। तदानीम् उद्भिद्रूपद्रव्येण इत्यपि वक्तुं शक्यते, समानमेव अस्ति। एवमेव उद्भित् शब्दार्थ निर्णयः अपि उभयत्र समानः, व्युत्पत्तिः उभयत्र समाना एव अस्ति। तर्हि कथं निर्णयः इति कः पृच्छति? पूर्वपक्षी पृच्छति। पश्यन्तु, एवं भवता उक्तमपि गुणविधि नामधेयत्वयोः शब्दनिर्वचन साम्यात् न निर्णयः इति चेत् एतावत्पर्यन्तं पूर्वपक्षिणां प्रश्नः। मैवम्, अत्र मम पक्षे साधकयुक्तिः अस्ति, विनिगमकं किञ्चित् अस्ति। किं तत्? पश्यन्तु, सामानाधिकरण्यस्य निर्णायकत्वात्। सामानाधिकरण्यं मम पक्षे निर्णायकं भवति, भवतां पक्षे तद् न लभ्यते। किं तत्? तन्निरूप्यते। पश्यन्तु, उद्भिन्नामकेन यागेन फलं कुर्यात् इत्युक्ते सामानाधिकरण्यं लभ्यते। गुणत्वे तु खनित्रेण साध्यः यः यागः तेन इत्येवं वैयधिकरण्यं स्यात्। समानार्थकत्वं समानविभक्तिकत्वं सर्वं लभ्यते सिद्धान्ति पक्षे। कथं? पश्यन्तु, उद्भित् इति कर्मणः नामधेयमिति चिन्तयतु। तर्हि वाक्यार्थः कः भवति? उद्भिन्नामकेन यागेन पशुरूपं फलं भावयेत् इति वाक्यार्थः भवति। तत्र उद्भिन्नामकेन इति पदेन कः पदार्थः उच्यते? यागः उच्यते वा तद् अतिरिक्तः कश्चन पदार्थः उच्यते वा? यागः एव उच्यते। तर्हि उभयोः पदयोः समानार्थबोधकत्वं वर्तते। अत एव अस्माभिः कथम् उच्यते? उद्भिन्नामकेन यागेन पशुरूपं फलं भावयेत् इत्युच्यते। तर्हि सामानाधिकरण्यं लभ्यते। सामानाधिकरण्ये संभवे तत्यागः न कर्तव्यः, तस्य त्यागः न कर्तव्यः। तदेव अत्र उच्यते, मम पक्षे एतादृश सामानाधिकरण्यं लभ्यते, भवतां पूर्वपक्षिणां मते तु न लभ्यते। कुतः? तेन एवं वक्तुं न शक्यते। उद्भिन्नामक द्रव्य साध्येन यागेन इति वक्तव्यम्। आदौ उद्भित्
शब्दार्थभूतस्य द्रव्यस्य यागे अन्वयः वक्तव्यः करणत्वेन सम्बन्धेन। ततः परं यागस्य करणत्वेन कुत्र अन्वयः भावनायाम् अन्वयः। मया तु अन्वयरीतिः क्रमेण नोचते, केवलं पदार्थस्य कुत्र अन्वयः इत्येव उच्यते। तत्रापि पश्यन्तु, उद्भिदा इत्यत्र उद्भिद शब्देन यागः नोच्यते। उद्भिदा इत्यत्र दध्ना इति वत् द्रव्यनिष्ठं करणत्वमेव उच्यते, न तु यागनिष्ठं करणत्वं। तर्हि उद्भिदा यागेन इति अन्वयः न भवति। तदेव अत्र वदति, पश्यन्तु, उद्भिन्नामकेन यागेन फलं कुर्यात् इत्युक्ते सामानाधिकरण्यं लभ्यते। गुणत्वे तु उद्भिद शब्दस्य गुणपरत्वे तु खनित्रेण साध्यः यः यागः तेन पशुरूपं फलं भावयेत् इति वाक्यार्थः वक्तव्यः स्यात्। गुणत्वे तु खनित्रेण साध्यः यः यागः तेन इत्येवं वैयधिकरण्यं स्यात्। अर्थः गृहीतः वा? यदि खनित्रवता यागेन इति सामानाधिकरण्यं योज्येत तदा मत्वर्थलक्षणा प्रसज्येत। सामानाधिकरण्य सिद्ध्यर्थं किं कर्तव्यमस्ति? लक्षणा वक्तव्या। अस्माभिः पूर्वम् एतादृशं स्थलं किञ्चित् दृष्टं, किं स्मर्यते वा? सोमेन यजेत। समीचीनं। सोमेन यजेत इत्यत्र सोमशब्दस्यैव लक्षणया सोमवान् यागः इत्यर्थः उक्तः। प्रकृत प्रातिपदिकस्यैव लक्षणया सोमवान् यागः अर्थः। अत एव सामानाधिकरण्यं तत्र सिद्धं सोमवता यागेन इति। तर्हि द्रव्यवाचकस्य यागवाच सामानाधिकरण्य सिद्ध्यर्थं लक्षणाम् अंगीकृत्य अस्माभिः कथंचित् तत्र व्यवहारः कृतः। सोमवता यागेन इत्यर्थः उक्तः। तद्वत् प्रकृतस्थले अपि उद्भिद शब्दस्य सामानादि याग यजिधातुना सह सामानाधिकरण्य सिद्ध्यर्थं लक्षणा अंगीकर्तव्या इति भवति दोषः। लक्षणा अंगीकरणमेव अत्र दोषः। लक्षणां विनापि वाक्यार्थः सम्पत्स्यते चेत् किमर्थं लक्षणा वक्तव्या? तदेव वदति अत्र, खनित्रवता यागेन इति सामानाधिकरण्यं योज्येत यदि तदा मत्वर्थलक्षणा प्रसज्येत। तस्मात् उद्भिदादिपदं नामधेयम्। दध्नाजुहोति व्रीहिभिर्यजेत इत्यादिषु द्रव्य विशेषे दध्यादि शब्दानाम् अत्यंत रूढ़तया यागनामत्व असंभवात् अगत्या गुणत्वमाश्रितम्। एवं उच्यते चेत् पूर्वपक्षी येनां युक्तिं प्रदर्श्य एव दध्नाजुहोति इत्यत्रापि दधिशब्दस्य कर्मनामधेयत्वमस्तु इति वदेत्। सामानाधिकरण्य सिद्धिः तत्रापि भवितुमर्हति। भवता अत्र उद्भिद शब्दस्य गुणसमर्पकत्वं नास्ति, कर्मनामधेयत्वम् इति कया युक्त्या अंगीकृतम् इति चेत् सामानाधिकरण्य सिद्ध्यर्थम् इति उच्यते। तर्हि समानया युक्त्या एव दध्नाजुहोति इत्यत्रापि दधिशब्दस्य कर्मनामधेयत्वमस्तु इति कः पृच्छति? पूर्वपक्षी पृच्छति। तथा वक्तुं न शक्यते इति उत्तरं। कुतः न शक्यते? दधिशब्दार्थः लोके अत्यन्तं प्रसिद्धः द्रव्यम् इति। उद्भिद शब्दस्य तु तथा अर्थप्रसिद्धिर्नास्ति इति कृत्वा एवं निर्णयः क्रियते। यदि तस्यापि शब्दस्य अर्थः लोके अत्यन्तं प्रसिद्धः द्रव्यबोधकत्वेन, द्रव्यमेव अर्थः इति प्रसिद्धं लोके, तर्हि क्लेशो नास्ति। तत्रापि गुणः एव विधीयते इति वक्तुं शक्यते। तथा नास्ति, प्रसिद्धिर्नास्ति इति कृत्वा अत्र सामानाधिकरण्य सिद्ध्यर्थं कर्म नामधेयत्वम् अंगीक्रियते। दध्नाजुहोति इत्यादौ तु तथा वक्तुं न शक्यते। दध्यादि शब्दानाम् अर्थः अत्यन्तं प्रसिद्धः। दध्नाजुहोति
दीहिभिर्यजेत इत्यादिषु द्रव्य विशेषे दध्यादि शब्दानाम् अत्यंत रूढतया यागनामत्व असंभवात् अगत्या गुणत्वम् आश्रितम्। पङ्क्त्यर्थः अवगतः वा? अवगतः। सोमेन यजेत तत्र किमर्थं सोमशब्दार्थस्तु लोके प्रसिद्धः। तर्हि तत्र बलात् किमर्थं मत्वर्थलक्षणाम् अङ्गीकृत्य सोमवता इति सामानाधिकरण्यं सम्पादितं। दध्नाजुहोति इत्यत्र यथा दधिशब्दार्थः प्रसिद्धः तद्वदेव सोमशब्दार्थोऽपि प्रसिद्धः एव इति चेत् तत्र अन्या युक्तिः वर्तते। अर्थात् तत्र यागविधायकं वाक्यान्तरं किञ्चित् न लभ्यते इति कारणम्। सोमेन यजेत इत्यत्रापि अप्रसिद्धार्थ नामधेयत्व कल्पनातः वरं प्रसिद्धार्थद्वारेण लक्षणाश्रयणम् इत्यभिप्रेत्य, अर्थात् सोमशब्दस्य साक्षात् गुण कर्मनामधेयत्वम् इति नोक्तं। सोमशब्दस्य गुणः एव अर्थः, कुतः लोके प्रसिद्धिः तथैव अस्ति इति कृत्वा, एवं प्रसिद्धिः अस्ति इति कृत्वा एव सोमशब्दस्य गुणः अर्थः गृहीतः। तद्वान् यागः इति बोधयितुं मत्वर्थलक्षणापि अङ्गीकृता। तदेव वदति सोमेन यजेत इत्यत्रापि अप्रसिद्धार्थ नामधेयत्व कल्पनातः अस्य शब्दस्य अयम् अभिप्रायः। सोमशब्दस्य द्रव्यम् अर्थः इति लोके प्रसिद्धं, तत् त्यक्त्वा सोमशब्दस्य द्रव्यं नार्थः कर्मणः नामधेयमिदम् इति कथनापेक्षया लोकप्रसिद्धार्थमेव स्वीकृत्य सामानाधिकरण्य सिद्ध्यर्थं मत्वर्थलक्षणा अङ्गीकृता। अप्रसिद्धार्थ नामधेयत्व कल्पनातः वरं प्रसिद्धार्थद्वारेण लक्षणाश्रयणम् इत्यभिप्रेत्य सोमद्रव्यवता यागेन इति मत्वर्थलक्षणा स्वीकृता। उद्भिद्शब्दस्य तु लोकप्रसिद्ध अर्थ अभावात् उक्तरीत्या नामत्वं युक्तम्। अर्थः गृहीतः वा? प्रयोजनं तु एतादृश विचारस्य प्रयोजनं किमस्ति? नाम्नः सर्वत्र व्यवहारः एव प्रयोजनम्, न हि अन्तरेण नामधेयं विना इत्यर्थः। ऋत्विग्वरणादिषु अनेन अहं यक्ष्ये इत्याख्यान उपायः लघुः कश्चिदस्ति। यदि कर्मणः किञ्चित् नाम न भवति इति चिन्तयतु, तर्हि ऋत्विग्वरणार्थम् एवम् उच्यते किल, अहम् एतत् कर्म करिष्यामि। तत्र एतत् कर्म इति किं तत् कर्म? नामधेयं विना कथं तस्य उल्लेखः क्रियते? अतः अन्यः उपायः नास्ति। अतः नामधेयस्य प्रयोजनं वर्तते। तदेव वदति न हि अन्तरेण नामधेयं विना ऋत्विग्वरणादिषु अनेन अहं यक्ष्ये इति आख्यान उपायः लघुः कश्चिदस्ति, न हि कश्चिदस्ति। तस्मात् उद्भिदादिकं नामधेयम् इति अधिकरणम् अत्र समाप्यते। अधुना श्लोकः पठ्यते। गुणोऽयं नामधेयं वा। उद्भिदा यजेत इत्यत्र विद्यमान उद्भिद शब्दः गुणसमर्पकः वा अथवा नामधेयं वा इति संशयः प्रदर्श्यते। अनन्तरं खनित्रयस्य निरुक्तितः। खनित्रः एव अस्य शब्दस्य अर्थः। निरुक्तितः व्युत्पत्त्या ज्योतिष्टोमं समाश्रित्य पश्वर्थं गुणचोदना। तर्हि अत्र उद्भिद्रूप द्रव्यं विधीयते। किं कर्म आश्रित्य? ज्योतिष्टोम कर्म आश्रित्य। किमुद्देशेन? पशुरूप फलोद्देशेन इति पूर्वपक्षः अत्र निरूपितः। ज्योतिष्टोमं समाश्रित्य पश्वर्थं गुणचोदना इति। अनन्तरं सिद्धान्तः उच्यते फलोद्भेदात् समानैषा एषा निरुक्तिः समाना। फलोद्भेदकत्वेन उद्भिद शब्दः यागनामधेयं भवति
इति व्युत्पत्तिः उभयत्र समाना। तदेव अत्र उच्यते फलोद्भेदात् समानैषा एषा का निरुक्तिः, एषा निरुक्तिः समाना यागनाम्न्यपि, यागनामधेयत्वे अपि निरुक्तिः समाना। तर्हि नियामकं विनिगमकं किमस्ति इति चेत् नामत्वमुचितं यागसामानाधिकरण्यतः। उभयत्र निरुक्तिः समाना चेदपि सामानाधिकरण्येन नामत्वमेव उचितम् इति उच्यते। यागसामानाधिकरण्यतः नामत्वम् उचितम् इति समग्रोऽयं विषयः अत्र उक्तः। अत्रैव गुरुमतानुसारेण अधिकरणरचना क्रियते। लौकिके गणयागेस्य विधेयः सापेक्षतेति चेत् निरुक्त्या श्रौतयागस्य नामत्वान्निरपेक्षता। उद्भिदायजेत इत्ययं गुणविधिः न च अस्य कश्चित् श्रौतः आश्रयः लभ्यते। ततः लौकिकः मातृगणयागादिः आश्रयत्वेन अपेक्षणीयः। अत्र किमुच्यते, ज्योतिष्टोम प्रकरणे इदं वाक्यं नास्ति, अतः ज्योतिष्टोमः आश्रयः इति वक्तुं न शक्यते इति कृत्वा उद्भिद्रूप द्रव्यं फलोद्देशेन विधीयते इत्येव पूर्वपक्षः अस्तु, अथापि आश्रयः न लभ्यते इति कृत्वा श्रौतः आश्रयः न लभ्यते। पूर्वं किं भाट्टमते ज्योतिष्टोमः आश्रयः इति उक्तं, कथञ्चित् एतैस्तु तथा नोच्यते। ज्योतिष्टोमः आश्रयः न भवति, कुतः तस्मिन् प्रकरणे इदं वाक्यं नास्ति। तर्हि पश्यन्तु, उद्भिद् शब्देन द्रव्यं विधीयते, किमुद्देशेन विधीयते? पशुरूपफलोद्देशेन विधीयते। आश्रयः कः? कोऽपि नास्ति श्रौतः। तर्हि स्मार्तः स्मार्तं किञ्चित् कर्म आश्रयः अस्तु इति वदति पूर्वपक्षी। उद्भिदायजेत इत्ययं गुणविधिः न च अस्य द्रव्यस्य कश्चित् श्रौतः आश्रयः लभ्यते। श्रौतं किञ्चित् कर्म आश्रयत्वेन न लभ्यते। ततः तस्मात् कारणात् लौकिकः मातृगणयागादिः, लौकिकः इत्युक्ते स्मार्तः वा, तत् किम् इति न ज्ञायते, मातृगणयागादिः आश्रयत्वेन अपेक्षणीयः। तस्मिन् यागे गुणः अयं विधीयते। लौकिकः यः यागः स्मार्तः वा, तत्र फलोद्देशेन एतादृश उद्भिद्द्रव्यं विधीयते इति वाक्यार्थः गुरुमते पूर्वपक्षे। तस्मिन् यागे गुणः अयं विधीयते। तथा सती सापेक्षत्वात् इत्युक्ते पश्यन्तु, उद्भिदायजेत इति तु श्रौतं वाक्यम्, अनेन यद् द्रव्यं विधीयते तत् लौकिककर्माश्रितं वर्तते, लौकिककर्म अपेक्षितं वर्तते। तद्विना लौकिककर्म विना आश्रयलाभः अत्र न भवति। तस्मात् इतर सापेक्षत्वात् इदं वाक्यम् अप्रमाणम् इति कः कथयति? पूर्वपक्षी कथयति। अत्र पूर्वपक्षः सम्यक् गृहीतः वा? गृहीतम्। सम्यक्। तदेव अत्र वदति, तथा सति। तथा सति इत्युक्ते लौकिककर्म आश्रयः चेत् आश्रयत्वे सति सापेक्षत्वात् अप्रामाण्यम् अस्याः चोदनायाः इति प्राप्ते, पूर्वपक्षे प्राप्ते उच्यते। मैवं पूर्वोक्तनिरुक्त्या इत्युक्ते उद्भिद्यते पशुरूपं फलम् अनेन इति व्युत्पत्त्या कर्मवाचकत्वस्वीकारात् पूर्वोक्तनिरुक्त्या श्रौतयागनामत्वे सति निरपेक्षत्वात् प्रामाण्यम् अस्याः श्रुतेः वर्तते एव इति उच्यते। अयमेव विषयः श्लोके सङ्गृहीतः। लौकिके गणयागे इदं द्रव्यम् अनेन वाक्येन विधीयते। उद्भिद्रूप खनित्रादि द्रव्यं किञ्चित् विधीयते इति कृत्वा
विधेः सापेक्षता सापेक्षता अस्ति चेत् किम् अप्रामाण्यम् इति चेत् एतावत्पर्यन्तं पूर्वपक्षः निरुक्त्या उद्भिद्यते पशुरूपं फलमिति व्युत्पत्त्या श्रौतयागस्य नामत्वात् निरपेक्षता अस्त्येव इति कृत्वा प्रामाण्यं सिद्धम् इति एतावता इदम् अधिकरणं समाप्तम्। वदन्तु। निरपेक्षता कस्य अस्ति इत्युक्ते कस्य विधेः अस्ति? विधेः विधिः यदि लौकिकं किञ्चित् अपेक्षितं भवति अपेक्षितः भवति विधिः तर्हि अन्य सापेक्षत्वात् तस्य विधेः अप्रामाण्यं भवेत्। न श्रौतस्य सापेक्षत्वात् लौकिकस्य निरपेक्षत्वम् इति वा? तथा नास्ति। उद्भिदा यजेत इति तु श्रुतिवाक्यमस्ति। अनेन वाक्येन द्रव्यं किञ्चित् विधीयते। द्रव्यस्य आश्रयीभूतं कर्म कुत्र अस्ति? श्रौतविहितं कर्म किमपि न लभ्यते इत्युक्तम्। तर्हि द्रव्यविधानार्थम् अस्याः श्रुतेः उद्भिदा यजेत इति श्रुतेः कस्मिन् विषये अपेक्षा वर्तते? नाम विषये अपेक्षा। नाम विषये वा? नावगतम्। आश्रयीभूत कर्मणः विषये अपेक्षा अस्ति। तर्हि विधिः स्वविधेय सिद्ध्यर्थं लौकिकं कर्म किञ्चित् अपेक्षितं अपेक्ष्य तिष्ठति। अवगतं वा अधुना? न अवगतं न। तर्हि सापेक्षत्वम् अस्ति न वा श्रुतेः? नास्ति न। सापेक्षत्वम् अस्ति पूर्वपक्षरीत्या। पश्यन्तु, विधिः किञ्चित् विधत्ते किल? दध्ना जुहोति इत्यत्र दधि विधीयते। तत्र अपेक्षा अस्ति श्रुतेः। कस्मिन् विषये? उद्देश्यं किमिति। तत्रापि दध्ना जुहोति इत्यस्मिन् वाक्ये एव हू धातुः अस्ति इति कृत्वा क्लेशो नास्ति। तदेव उद्देश्य समर्पकं भवति। तद्वत् उद्भिदा यजेत पशुकामः इत्यत्र पश्यन्तु, दध्ना इन्द्रियकामस्य जुहुयात् इति वर्तते वा? दध्ना इन्द्रियकामस्य जुहुयात् इति वर्तते किल वाक्यं। तत्र दधि विधीयते। आश्रयीभूतं कर्म तत्र तेनैव वाक्येन अवगम्यते न वा? अवगम्यते न। अवगम्यते। समीचीनं समीचीनं। दध्ना इन्द्रियकामस्य जुहुयात् इत्यत्र हू धातुः अस्ति किल? स एव धातुः आश्रय समर्पकः इति कृत्वा अन्यस्य अपेक्षा नास्ति। अन्यस्य नाम अन्यवाक्यस्य वा? अन्यवाक्यस्य इत्युक्ते श्रुतिवाक्यस्य वा लौकिकस्य वा अपेक्षा एव नास्ति। पूर्वमेव अग्निहोत्रं जुहुयात् उक्तत्वात् न ಅದಕ್ಕೆ ಅಪೇಕ್ಷೆ ಬೇಡ ಅನ್ಸುತ್ತೆ। सम्यक् भवता यदुच्यते तत् सम्यक्। पश्यन्तु, दध्ना इन्द्रियकामस्य जुहुयात् इत्यत्र हू धातुः होम सामान्यमेव बोधयति। सः होमः कः इति तु अग्निहोत्रं जुहोति इति प्रकरणात् अवगतम्। परन्तु तस्मिन्नेव वाक्ये आश्रयसमर्पकपदम् अस्ति न वा? हू धातुः अस्ति, अतः क्लेशो नास्ति। परन्तु उद्भिदा यजेत पशुकामः इत्यत्र यदि उद्भिद शब्दस्य द्रव्यमर्थः तद्द्रव्यं किमुद्देशेन विधीयते इति पृष्टे श्रौतं कर्म किञ्चित् उपस्थितं न भवति। कुतः? इदं वाक्यम् एकस्मिन् प्रकरणे न पठितम् इति कृत्वा। तर्हि आश्रयीभूतं कर्म किम्? श्रौतं कर्म किमपि नास्ति इति कृत्वा लौकिकं कर्म किञ्चित् वक्तव्यम्। स्मार्तं वा लौकिकं वा। तर्हि इदं वाक्यं श्रुतिवाक्यं स्वविधेय समर्पणार्थं
आश्रयीभूतं कर्म किञ्चित् अपेक्ष्य तिष्ठति तर्हि सापेक्षकं न वा? सापेक्षमेव। अत एव सापेक्षारूपम् अप्रामाण्यं वर्तते। अन्य सापेक्षारूप अप्रामाण्यम् अधुना सम्यक् अवगतं वा? अधुना अवगम्यते न। अत्र समापयामः। वागीशाद्यास्य मनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्याः स्युः तं नमामि गजाननं। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः।